गुरुर्ब्रह्म गुरुर्देवो महेश्वरः परब्रह्म तस्मै श्री गुरवे नमः शुक्लाम्बरधरं विष्णुं सशिवर्णं चतुर्भुजं प्रसन्नवदनं जायेत्सर्वविघ्नोपशान्तये श्रीमद्भगवद्गीतासम्पूर्णपारायण वकटव अध्यायमु अर्जुनविषादयोगमु धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाच्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजावचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च योडां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र सूरामहेश्वासा भीमार्जुनसमायुधि युयुदानो विराटच्च द्रुपदच्च महारथः दृष्टकेतुश्चेकितानः काशीराजच्च वीर्यवान् पुरुजित्कुन्तीभोजच्च सैव नरपुङ्गवः युदामन्युच्च विक्रान्त उत्तमौजाच्च वीर्यवान् सौभद्रो द्रौपदेयाच्च सर्व एव महारदाः अस्माकं तु विशिष्टा ये नायका मम सैन्यस्य संज्ञादं तान् द्रवीमि ते भवान् भीष्मच्च कर्णच्च कृपच्च समितिञ्जयः अश्वत्थामाभिकर्णच्च विकर्णच्च च अन्ये च बहवशूरा मदर्थेत्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं द्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यदा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भी भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्कं दद्मौ प्रतापवान् ततः शङ्काच्च भैर्यच्च पणवानकगोमुखाः सहसैवाव्यहन्यन्तसशब्दस्तुमुलोऽभवत् ततः स्वेतर्हयोर्युक्तै महति स्यन्दने स्थितौ माधवः पाण्डवच्चैव दिव्यौ शङ्कौ प्रदद्मतु पाञ्चजन्यं ऋशिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्कं भीमकर्मा अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवच्च सुगोषमणिपुष्पकौ काश्यच्च परमेश्वासः शिखण्डी च महारदः दृष्टद्युम्नो विराटच्च सा पराजितः द्रुपदो द्रौपदेयाच्च सर्वशः पृथिवीपते सौभद्रच्च महाबाहुः शङ्कान् दद्मुप्रदक्प्रदक् पृथक् सघोषो दात्रराष्ट्राणां हृदयानि व्यधारयत् नभच्च पृथिवीं चैव तुमुलोऽव्यनुनादयन् अदव्यवस्थितान् दृष्ट्वा दात्रराष्ट्रान् कपिध्वजः प्रवृत्ते सस्वम्पाते दनुरुज्यं यपाण्डवः हृषिकेशं तदा वाक्यं मेदमाहमहीपते अर्जुन उवाच सेनयोरुभयेर्मध्ये रथं स्थापयमेच्छ्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः दात्रराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषिकेशो गुडाकेशेन भारतसेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षितां उवाच पादपश्यैतान् समवेतान् कुरुनिति पश्यति स्थितान् पार्दः पितॄनदः आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तदा स्वसुरान् सुहृदच्छ सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परया विष्णो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदु शरीरे मे रोमहर्षच्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नों भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्ये गोविन्द किं भोगैर्जीवितेन वा येषामर्दे काङ्क्षितं नो राज्यं भोगाः सुखानि च तैमेव स्थिता युद्धे प्राणां त्यक्वादनानि च आचार्याः पितरः पुत्राः स्तदैव च पितामहः मातुलाः स्वसुराः पौत्राः श्यालासम्बन्धिनस्तदा एतार्न हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु महीकृते निहत्यदात्रराष्ट्रार्णः का प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायनः तस्मान्नार्हा वयं हन्तुम् दार्त्रराष्ट्रान् स्वबान्धवान् स्वजनं हि कदं हत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति लोभोपहतचेतशः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कदं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिजनार्तन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मोभिभवच्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलश्रियः स्त्रीषु वार्ष्णेय जायते वर्णशङ्करः नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरुह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानां वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माच्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम अहो बतमहत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतीकारमस्रं शस्त्रपाणयः धात्रराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वा अर्जुनः रदूपस्त उपाविशत् विसृज्य ससरं चापं शोकसंविघ्नमानसः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः